श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्र। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्शत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अंजना सोनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्तह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमण पराक्रम श्रीराम भक्त मम परस्य च सर्वशत्रून् चतुर्वर्ण संभवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्ष्यै भक्ष्यै क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेन च रक्ष रक्ष हांग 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबल पराक्रमाय महाविपत्ति निवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रः। मम शत्रून् शूलेन छेदय छेदय, अग्निना ज्वालय ज्वालय, दाहय दाहय, उच्चाटय उच्चाटय, हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्शत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जना सूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्तह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्ष्यै भक्ष्यै क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेन च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्शत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जनासूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्ष्यै भक्ष्यै क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेन च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबल पराक्रमाय महाविपत्ति निवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्शत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जना सूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्षै भक्षै कुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेनं च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रें ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्छत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जनासूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्षै भक्षै क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेन च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय, अग्निना ज्वालय ज्वालय, दाहय दाहय, उच्चाटय उच्चाटय, हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्छत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जना सूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् पुंस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालय ज्वालय दाहय दाहय अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटय त्रोटय घातय घातय वध वध भूतसङ्घैः सह भक्षय भक्षय कूद्दचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामय भ्रामय भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेनं च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रें ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्शत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जनासूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्षै भक्षै क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेन च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रें ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्छत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जनासूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् पुंस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्ष्यै भक्ष्यै क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेनं च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय, अग्निना ज्वालय ज्वालय, दाहय दाहय, उच्चाटय उच्चाटय, हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्शत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जना सोनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालय ज्वालय दाहय दाहय अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटय त्रोटय घातय घातय वध वध भूतसङ्घैः सह भक्षय भक्षय क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामय भ्रामय भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेन च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्छत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अञ्जनासूनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजयं निमित्तं शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्ष्यै भक्ष्यै कुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेनं च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रमं मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः। विनियोगः। ॐ अस्य हनुमञ्शत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नानाछन्दांसि श्रीमन्महावीरो हनुमान् देवता मारुतात्मज ह्रौं इति बीजम् अंजना सोनु हस्प्रे इति शक्तिः ॐ हां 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 इति कीलकं श्रीराम भक्त ह्रां इति प्राणः श्रीराम लक्ष्मणानन्दकर ह्रां ह्रीं ह्रूं इति जीवः ममारातिपराजय निमित्त शत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः। ध्यानम्। ॐ ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्ध उपसङ्गात्रं पारावारपराक्रमं वामहस्तगदायुक्तं पाशहस्तकमण्डलुम् उद्यदक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ मन्त्रः। ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फ्रें ख्फ्रें हसौं हस्फ्रें हसौं नमो हनुमते त्रैलोक्याक्रमणपराक्रम श्रीरामभक्त मम परस्य च सर्वशत्रून् चतुर्वर्णसम्भवान् मुस्त्रीनपुंसकान् भूतभविष्यद्वर्तमानान् नानादूरस्थसमीपस्थान् नानानामधेयान् नानासङ्करजातिजान् कलत्रपुत्रमित्रभृत्य बन्धुसुहृत्समेतान् पशुशक्तिसहितान् धनधान्यादिसम्पत्तियुतान् राज्ञो राजपुत्रसेवकान् मन्त्री सचिवसखीन् आत्यन्तिकक्षणेन त्वरया एतद्दिनावधि नानोपायैर्मारै मारै शास्त्रैश्छेदै छेदै अग्निना ज्वालै ज्वालै दाहै दाहै अक्षय कुमारवत्पादलतलाक्रमणेनान शिलातलेन त्रोटै त्रोटै घातै घातै वध वध भूतसङ्घैः सह भक्ष्यै भक्ष्यै क्रुद्धचेतसा नखैर्विदारै विदारै देशादस्मादुच्चाटै उच्चाटै पिशाचवत भ्रंशै भ्रंशै भ्रामै भ्रामै भयातुरान् विंसज्ञान सद्यः कुरु कुरु भस्मीभूतान् उद्धूलै उद्धूलै भक्तजनवत्सल सीताशोकापहारक सर्वत्र मामेनं च रक्ष रक्ष हां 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 हुं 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 घे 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 हुं फट् स्वाहा। ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनः कामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रः मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय हुं फट् स्वाहा।